शुरू हो गया फलन। हरि ओम। नमोस्तु रामाय लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौशलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। अद्य समुपस्थिताः शेखरस्य व्याख्याने आचार्याः प्रतिभागिनः अस्य प्रबलस्य संयोजकाः अन्ये च उपस्थिताः सर्वेपि विद्वांसः पुनः अहं शेखरं व्याख्यातुं समुपस्थितोऽस्मि। भवन्तः सर्वे सावधानाः भवेयुः। मन्येऽहं ध्वनिरागच्छति, भवन्तः सर्वे शृण्वन्ति। ह्यः तद्धितेन यत्र उक्तानुक्तव्यवस्था विषयिणी चर्चा कारकप्रकरणे विहितास्ति सा चर्चा मया भवद्भिः साकं कृता। अभिधानञ्च प्रायेण तिङ्कृत तद्धित समासैः। तत्र तद्धित विषये दीक्षितेन यदुक्तं नागेशेन च यदुक्तं यत्किमपि अनयोर्मध्ये वैमत्यं तत्सर्वं वैमत्यं मया शेखरोक्तदिशा प्रतिपादितम्। समास विषये समासेन अभिधानं भवति इति दीक्षितस्य आशयः सिद्धान्तकौमुद्यां वर्तते। भवद्भिः सर्वैः सिद्धान्तकौमुदी अधीता। अभिधानञ्च प्रायेण तिङ्कृत तद्धित समासैः। तर्हि समासेन अभिधानं भवति। समासेनापि कश्चित् पदार्थः उक्तो भवति। यः पदार्थः उक्तो भवति तमेव पदार्थं बोधयितुं काचित् विभक्तिः नागच्छेत। तदर्थम् अनभिहिताधिकारः आवश्यकः इति दीक्षितेन सिद्धान्तकौमुद्यां प्रतिपादितम्। दीक्षितेन उदाहरणं दत्तं समासेन अभिधानस्य प्राप्तानन्दः। प्राप्तानन्दः इति समासेन कस्य अर्थस्य विधानं भवति। यस्मिन् अर्थे विभक्तिः प्राप्ता आसीत् तां विभक्तिं वारयितुं कर्मणि द्वितीया इत्यस्मिन् सूत्रे अनभिहिते इति विशेषणं देयम् आसीत्। तर्हि प्राप्तानन्दः इत्यत्र समासेन किं तावद् उक्तं भवति। प्राप्तः आनन्दः यम् एवं भूतः विग्रहः। अत्र बहुव्रीहि समासः। अन्न पदार्थं क्रोडीकृत्य अनेकमन्न पदार्थ इति सूत्रेण समासो भवति। समासे समासात् प्राग् विग्रहवाक्ये अन्न पदार्थः समस्यमान पदार्थातिरिक्तः पदार्थः अन्न पदार्थः अतिरिक्ततया भाषते। प्राप्तः आनन्दः यम् एवं भूतः प्राप्तानन्दः इति समस्तस्य पदस्य विग्रहवाक्यम्। तर्हि अस्मिन् विग्रहवाक्ये अन्न पदार्थः यम वर्तते। द्वितीयान्तं कर्म बोधकं पदं यम इति। एवंच प्राप्तः इत्यत्र प्रापूर्वक अपधातोः कर्तर्यक्ता प्रत्ययः येन सिद्धः भवति प्राप्तः इति। प्रापूर्वक आप्लिव्याप्तौ धातोः कर्तरि अक्ता प्रत्यय विधाने जाते प्राप्तः इत्यस्य सिद्धिः भवति। आनन्दः कर्ता वर्तते। प्राप्त
प्राप्त इत्यत्र प्रापूर्वक अपधातुत्तर जायमानः यः अक्ता प्रत्ययः कर्तरि आगतः तेन अक्ता प्रत्ययेन कर्तृत्वम् उक्तम् उक्ते च कर्तरि प्रथमा अतएव आनन्दः इत्यत्र प्रथमा आगता आनन्दः अत्र प्राप्तिक्रियायाः कर्ता वर्तते या प्राप्तः इत्यत्र प्राप्तिक्रिया वर्तते तस्याः क्रियायाः कर्ता आनन्दः एवञ्च तस्याः क्रियायाः प्राप्तिक्रियायाः कर्म किं वर्तते कर्म वर्तते यम इति मन्येऽहं विग्रहवाक्ये यानि यानि तत्त्वानि वर्तन्ते तेषां सर्वेषां तत्त्वानां यथाक्रमं विवरणं मया प्रस्तूयते। पुनः अहं कथयामि। अत्र प्राप्तः इत्यत्र प्रापूर्वक अपधातुः आपधातुः तस्मात् अक्ता प्रत्ययः कर्तरि आगतः कर्तरि अक्ता प्रत्यये कृते सति तेन अक्ता प्रत्ययेन कर्ता उक्तः उक्ते कर्तरि च प्रथमा भवति। तर्हि प्राप्तिक्रियायाः कर्ता कः यस्मिन् कर्तरि उक्ते प्रथमा आगता यतोहि अनुक्ते कर्तरि तृतीया गच्छति यः उक्तः सः प्रातिपदिकार्थः सम्पन्नः प्रथमा गच्छति। तर्हि प्राप्ति इत्यत्र या क्रिया वर्तते तस्या क्रियायाः कर्तृत्वम् आनन्दः इति वर्तते। आनन्दः आनन्दभूतः कर्ता अक्ता प्रत्ययेन उक्तः अतः उक्ते कर्तरि इदानीं प्रथमा आगता येन सिद्धः आनन्दः। तर्हि यस्मात् धातोः अक्ता प्रत्ययः आगतः सः धात्वर्थः प्राप्तिः तस्याः प्राप्ति क्रियायाः कर्म किमस्ति यम इति कर्म वर्तते। यादृशम् अन्न पदार्थ गतम कर्म कुक्षीकृत्य क्रोडीकृत्य अनेकमन्न पदार्थित सूत्रेण समासो भवति। अन्न पदार्थत्वं समस्यमान पदार्थातिरिक्त पदार्थत्वं अन्न पदार्थत्वं समस्यमान पदार्थः प्राप्तः आनन्दः तद अतिरिक्तः पदार्थः कर्म पदार्थः यम यम पदेन बोध्यं यत् कर्म तादृशं कर्म पदार्थं क्रोडीकृत्य अत्र समासो भवति अनेकमन्न पदार्थिति सूत्रेण समासो जातः सति समासे प्राप्तानन्दः इति रूपं सिद्धं भवति। तर्हि प्राप्तानन्दः इत्यस्य स एव अर्थः यः अर्थः विग्रहवाक्यात् भवति। प्राप्तः आनन्दः जम् एतस्माद् विग्रहवाक्यात् यः अर्थः आगच्छति तमेव अर्थं बोधयति समस्तं पदं प्राप्तानन्दिति। यतोहि वृत्तिविग्रहयोः समानार्थकत्व नियमः। यदि विग्रहात् कश्चित् अन्यः बोधः समासाद् अन्यः बोधः तदा समासो न भवति। यतोहि वृत्तिविग्रहयोः समानार्थकत्वम् इति नियमः। वृत्त्या यावान् अर्थः बुध्यते विग्रहेण तावान् एव अर्थः बुध्यते चेत् तदा समासो भवति इति सिद्धान्तः वर्तते। तादृशं सिद्धान्तं स्वीकृत्य सिद्धान्तकौमुद्याम् आचार्येण दीक्षितेन अनभिते इत्यस्य यत् प्रत्युदाहरणं दत्तं प्राप्तानन्दः इति। अत्र समासेन किं कः पदार्थः उक्तो भवति अत्र समासेन कर्म पदार्थः उक्तः जातः। यम इति प्राप्तः आनन्दः यम एतस्मिन् विग्रहे यम पदार्थं कुक्षीकृत्य समासो भवति अतः समासेन तत्र कर्म पदार्थः उक्तः। यदि उक्तः कर्म पदार्थः तर्हि उक्ते कर्मणि प्रथमा उक्ते कर्मणि द्वितीया न स्यात् कर्मणि द्वितीया इति सूत्रेण अतः अनभीते इति विशेषणं कर्मणि द्वितीया इत्यस्मिन् सूत्रे कर्मणि पदार्थे देयं येन प्राप्तानन्दः इत्यादौ द्वितीया न स्यात्। यदि केवलं कर्मणि द्वितीया इति सूत्रस्य अयमेव अर्थः स्यात् कर्मणि द्वितीया स्यात् तदा प्राप्तानन्दः इति शब्देनापि कर्म प्रतिपाद्यते। यम इति अर्थं कुक्षीकृत्य समासो जातः अतः समासेन अत्र प्राप्तिक्रियायाः कर्म प्रतिपाद्यते तस्मिन् कर्मणि द्वितीया आगच्छति सा द्वितीया न स्यात् अतः अनभीते इति अवश्यं कर्मणि द्वितीया इत्यस्मिन् सूत्रे विशेषणत्वेन देयमिति। अतएव अनभीते कर्मणि द्वितीया अनभीते किं प्राप्तानन्दः इति सिद्धान्तकौमुद्यां दीक्षितेन अनभीते इति विशेषणस्य व्यावर्त्यं प्रत्युदाहरणं दत्तम् इति दीक्षितस्य सिद्धान्तकौमुद्याम् अभिप्रायो वर्तते। किन्तु नागेशभट्टः न सहते दीक्षितं। कथं? नागेशः कथयति दीक्षितेन समासस्य यत् प्रत्युदाहरणं दत्तं तदपि समीचीनं नास्ति। कथमिति सर्वप्रथमं
नागेशः दीक्षितं प्रतिप्रक्षति दीक्षितं प्रक्षति यत् प्राप्तानन्दः इति वाक्यात् कथं भूतः बोधः श्रीमद्भिः अङ्गीक्रियते स्वीक्रियते समासाच्च कथं भूतः बोधः स्वीक्रियते इति आदौ श्रीमद्भिः प्रतिपाद्यम् इति नागेशभट्टः सर्वप्रथमं दीक्षितं प्रक्षति यत् विग्रहात् कथं भूतः बोधः समासाच्च कथं भूतः बोधः इति भवद्भिः आदौ उपस्थापनीयः। तर्हि दीक्षितं यदि प्रक्षति नागेशः तदा दीक्षितस्तावद् वदति। किं वदति दीक्षितः? दीक्षितः कथयति यत् प्राप्तः आनन्दः जम् इति विग्रहवाक्यात् अस्माभिः कीदृशः बोधः क्रियते तदा कथयति यत् कर्मक प्राप्तिकर्ता आनन्दः इति विग्रहात् बोधो भवति इति दीक्षितस्तावद् वदति सिद्धान्तकौमुद्यां। दीक्षितस्य हार्दं जानाति नागेशः, अतः नागेशः कथयति अवश्यं श्रीमद्भिः सिद्धान्तकौमुद्याम् एतावान् अर्थः बुध्यते यत् कर्मक प्राप्तिकर्ता आनन्दः एतावान् बोधः विग्रहवाक्यात् श्रीमद्भिः अङ्गीक्रियते इति नागेशभट्टः दीक्षितं तावत् ज्ञात्वा विज्ञाय इदानीं विग्रहवाक्यात् अयम् अर्थः आगच्छति इति दीक्षितस्तावत् तम् अर्थं स्वीकरोति। पुनश्च तावत् नागेशः प्रक्षति दीक्षितं समासात् कथं भूतः बोधः श्रीमद्भिः अङ्गीक्रियते। मन्येऽहं सर्वैरवगतं विग्रहवाक्यात् कथं भूतः बोधः दीक्षितैः स्वीक्रियते यत् कर्मक प्राप्तिकर्ता आनन्दः अयं भूतः एवं भूतः बोधः दीक्षितैः अङ्गीक्रियते। विग्रहात् प्राप्तः आनन्दः जम् इति विग्रहात् तर्हि समासात् कथं भूतः बोधः दीक्षितस्तावत् स्वीक्रियते इत्यपि तावत् इदानीं नागेशभट्टः वदति यत् सः कथयति कि समासात् बोधः कीदृशः भवद्भिरङ्गीक्रियते आनन्दकर्तृक प्राप्तिकर्म आनन्दकर्तृक प्राप्तिकर्मी भूतः पुरुषः यथा प्राप्तम उदकम जम उदक कर्तृक प्राप्तिकर्मी भूतो ग्रामः तथैव प्राप्तः आनन्दः यम इत्यत्र आनन्दकर्तृक प्राप्तिकर्म प्राप्तिकर्मी भूतः कश्चित् पुरुषः एवं भूतः बोधः समासात् श्रीमद्भिः अङ्गीक्रियते। तर्हि उभयोः वैलक्षण्यमागतम्। विग्रहवाक्यात् कश्चन अन्यः बोधः श्रीमद्भिः अङ्गीकृतः समासात् कश्चित् अन्यः बोधः श्रीमद्भिः अङ्गीकृतः। विग्रहवाक्यात् यत् कर्मक प्राप्तिकर्ता आनन्दः एवं भूतः बोधः विग्रहात् स्वीकृतः एवंच आनन्दकर्तृक प्राप्तिकर्म एवं भूतः बोधः समासात् स्वीकृतः इति अत्र विशेष विशेषण भाव व्यत्यासम् अंगीकृत्य एकार्थी भावः श्रीमद्भिः कल्प्यः आसीत्। मन्येऽहं श्रीमद्भिरवगतं यत् विशेषण भावः विग्रहात् बोधः पुनः अहं कथयामि भवन्तः सर्वे विद्वांसः शृण्वन्तु। प्राप्तः आनन्दः यम् इति विग्रहात् कथं भूतः बोधः यत् कर्मक प्राप्तिकर्ता आनन्दः प्राप्तिकर्ता आनन्दः यत् कर्मक यम इत्यस्य अर्थः यम आनन्दः प्राप्तः यम प्राप्तः आनन्दः तो यम प्राप्तः आनन्दः इत्यस्य अर्थः यत् कर्मक प्राप्तिकर्ता आनन्दः इति विग्रहात् श्रीमद्भिः बोधः स्वीकृतः। एवञ्च आनन्दकर्तृक प्राप्तिकर्म इत्याकारकः बोधः समासात् स्वीकृतः। तर्हि समासे विशेषण भावः भिन्नः। समासे तावत् प्राप्तिकर्म इति विशेष्यम् आनन्दकर्तृक प्राप्तिकर्म तर्हि आनन्दकर्तृक कर्तृप्राप्तिकर्म एतावान् बोधः। एवञ्च विग्रहात् यत् कर्मक प्राप्तिकर्ता आनन्दः आनन्दविशेषकः बोधः समासे कर्म विशेषकः बोधः। तर्हि विग्रहात् कश्चित् अन्यः बोधः समासात् कश्चित् अन्यः बोधः बोधे तावद् वैपरीत्यं विशेषण भाव व्यत्यासं स्वीकृत्य आगतः। विग्रहात् बोधे विशेष्यं किमपि भिन्नम् आसीत् समासात् बोधे विशेष्यं तावत् किमपि भिन्नम् आसीत्। भिन्नस्तावद् विशेषण भावः विग्रहे तावत् भिन्नः विशेषण भावः तादृशं भिन्न विशेषण व्यत्यासं स्वीकृत्य एव एकार्थी भावः श्रीमद्भिः अङ्गीकृतः।
तर्हि एवं भूतः भिन्नः भिन्नः विशेष विशेषण भाव व्यत्यासेन विशेष विशेषण भावस्य परिवर्तनं कृत्वा तत्र एकार्थी भावः श्रीमद्भिः कल्पितः। कथं विग्रहात् विशेष विशेषण भावः भिन्नः, समासे विशेष विशेषण भावः भिन्नः, तत्र किं बीजमासीत् जेन बीजेन समासे विशेष विशेषण भावः भिन्नः, विग्रहवाक्ये विशेष विशेषण भावः भिन्नः, अत्र किं बीजमासीत्। तदा नागेशभट्टः कथयति दीक्षितस्य हृदि इदमेव बीजमासीत् यद् एकार्थी भाव महिम्ना, एकार्थी भाव रूप शक्त्या तत्र विशेष विशेषण भावे विशेष विशेषण भाव व्यत्यासेन श्रीमद्भिः अर्थः परिकल्पितः। एवं भूतः बोधः भवद्भिः परिकल्पितः। तर्हि यदि एवं भूतः बोधः प्राप्तानन्दः इत्यत्र अंगीक्रियते, यत् कर्म प्राप्तिकर्ता आनंदः यदि विग्रहात् स्वीक्रियते, आनंदकर्तृक प्राप्ति कर्मी भूतः पुरुषः एवं समासात् स्वीक्रियते, विशेष विशेषण भाव व्यत्यासेन एकार्थी भावः श्रीमद्भिः कल्पते, तदा क्षतिः किं भविष्यति? क्षतिः इयमेव भविष्यति यद् विशेष विशेषण व्यत्यासेनैव एकार्थी भावः तावत् अतिरिक्तः एकार्थी भावः विशेष विशेषण भाव व्यत्यास पूर्वकः एकार्थी भावः श्रीमद्भिः कल्पितः। यद्यपि यावान् बोधः विग्रहात् यत् यम उपजीव्यम स्वीकृत्य यत् धार्मिक यद् विशेष्यम अंगीकृत्य विग्रहात् बोधः भवति तमेव उपजीव्यम स्वीकृत्य समासात् बोधः स्वीकर्तव्यः, तदा समानम एकार्थी भावो भवति। यतोहि समासगतम एकार्थी भावम विग्रहवाक्ये अलौकिके विग्रहवाक्ये आरोप्य समास विधायक सूत्राणां प्रवृत्ति, अन्यथा यदि अलौकिके विग्रहवाक्ये समासगतम एकार्थी भावम आरोप्य यदि समासः न क्रियते तदा तत्र सूत्राणां प्रवृत्तिः एव न स्यात्। यतोहि समास विधायक सूत्राणाम् अयमेव अर्थः समर्थेन सुबन्तेन साकं समस्यति। सामर्थ्यं नाम समासे एकार्थी भावः, अलौकिके वाक्ये एकार्थी भावः अस्त्येव नहीं, तर्हि कथं समासो भविष्यति? अतः वक्ष्यमाणं समासगतम् एकार्थी भावम् अलौकिके विग्रहवाक्ये आरोप्य तत्तत् समास विधायक सूत्राणां प्रवृत्तिः इति सर्वैः वैयाकरणैः अंगीक्रियते। अतएव विग्रहात् यावान् बोधः स एव बोधः तत्र समासात्, समासात् वक्ष्यमाणः यावान् वक्ष्यमाणः बोधः तावान् बोधः विग्रहात् अंगीकर्तव्यः। अतएव एकार्थी भावस्य आरोपः अलौकिके वाक्ये क्रियते। किंतु श्रीमद्भिः दीक्षितैः कश्चित् विग्रहात् अन्यः बोधः समासात् अन्यः बोधः एतावान् एकार्थी भावः एक विशेष विशेषण भाव व्यत्यास पूर्वकः एकार्थी भावः दीक्षितेन कल्पितः इति अयमेव दोषः। एवं भूतः व्यत्यास पूर्वकम् एकार्थी भावः केनापि शाब्दिकेन नांगीकृतः दीक्षितातिरिक्तेन केनापि, किंतु दीक्षितेन एतावान् एकार्थी भावः विशेष विशेषण भाव व्यत्यास पूर्वक एकार्थी भावः अंगीकृतः अन्यैः कैश्चित् शाब्दिकैः अद्यावधि व्यत्यास पूर्वकः एकार्थी भावः नांगीकृतः। अतः दीक्षित मते अयमेव दोषः यत् विग्रहाद् भिन्नः समासाद् भिन्नः तद् तादृश बोध स्वीकारे तादृश व्यत्यास पूर्वक एकार्थी भावस्य अतिरिक्ता कल्पना यत् करणीया भवति तत् कल्पना अतिरिक्ता तद् गौरवाय अस्ति। अतएव दीक्षित मते प्रथमं तावत् प्राप्तानन्दः इत्यत्र बोधे दोषः। किंच नागेशभट्टः कथयति वृत्ति विग्रहो समानार्थत्व भंगश्च। कस्मते भंगः? दीक्षित मते। यतोहि विवरण विव्रिमाणयोः समानार्थकत्वं वृत्ति विग्रहयोः समानार्थकत्वम् इति सर्वैः शाब्दिकैः अभ्युपेयते, किंतु दीक्षितः इदानीं नाभ्युपेयते इति नागेशस्य अभिप्रायः। नागेशः कथयति केवलं दीक्षितः एव एवमस्ति यद् विग्रहाद् भिन्नं बोधम् अङ्गीकरोति समासाद् भिन्नं बोधम् अङ्गीकरोति।
न कोपि एवं भूतः कश्चिद आचार्यः यदि एतादृशं भिन्नं भिन्नं बोधम अंगीकरोति। अतः दीक्षित मते वृत्ति विग्रहेयोः समानार्थकत्व भंगापत्तिः अतएव प्राप्तानन्दः इत्यत्र यः बोधः दीक्षितैः अंगीकृतः स बोधः आदौ त्याज्यः प्रत्युदाहरणम् अनिभीताधिकारस्य भविष्यति न वा इति अन्या कथा। अनिभीते किं प्राप्तानन्दः इति उदाहरणं संभवति न वा इति अन्या कथा। सर्वप्रथमं दीक्षितेन प्राप्तानन्दः इति समासेन यादृशः बोधः अभ्युपेयते समासात् यादृशः बोधः अंगीक्रियते तं बोधं न तावत् अहं स्वीकरोमीति नागेशभट्टः कथयति। अतएव वृत्तिविग्रहयोः समानार्थकत्वभङ्गश्च इति नागेशः दोषद्वयं दीक्षित मते दीक्षित स्वीकृते बोधे दोषद्वयं नागेशभट्टः दत्तवान्। किंच इदानीं शेखरं पश्यन्तु भवन्तः कीदृशं दोषान्तरं लिखति दोषान्तरम् उपस्थापयति नागेशभट्टः। किंच सर्वप्रथमम् अहं कथयामि शेखरस्य पंक्तिद्वयं यस्य विवरणं यस्य व्याख्यानं मया विहितम्। एवम् इत्यस्य अर्थः अनिभीताधिकार विषये यत् प्रत्युदाहरणं प्राप्तानन्दः इति दत्तं दीक्षितेन तत्स्वीकारे सर्वप्रथमम् अहम् अर्थम् उपस्थापयामि इति लिखति। एवं प्राप्तानन्दः इत्यादौ यत्कर्म प्राप्तिकर्ता आनन्दः इति विग्रहवाक्यात् बोधे समासतश्च आनंदकर्तृक प्राप्तिकर्म एवं भूते बोधे विशेष विशेषण भाव व्यत्यासेन एकार्थी भावः दीक्षितेन कल्प्यः स्यात् अयमेव दोषः। यदि कश्चित् मनुष्यः वर्तते तस्य मनुष्यत्वेन व्यवहारः न स्यात् पशुत्वेन व्यवहारः स्यात् तदा पशुत्वेन व्यवहारः इति अयमेव दोषः। अयं मनुष्यः नायं पशुः किन्तु पशुः पशु इति व्यवह्रियते तदा अयमेव दोषः। एवं भूतः एकार्थी भावः क्वचिदपि कल्पितः न वर्तते। इदानीं नूतनस्तावदेकार्थी भावः विशेष विशेषण भाव व्यत्यासपूर्वकः दीक्षितेन कल्पितः अतएव अत्र अयमेव दोषः कल्प्यः स्यात् इति प्रथमो दोषः। तदनन्तरम् अग्रे कथयति नागेशभट्टः वृत्ति विग्रहयोः समानार्थकत्वभङ्गश्च इति चकारेण दोषान्तरस्य समुच्चयः। द्वितीयः दोषः द्वितीयं तावत् दूषणं विद्यते दीक्षितमते वृत्ति विग्रहयोः समानार्थकत्वभङ्गापत्तिः। विग्रहात् भिन्नः बोधः समासात् भिन्नः बोधः इति वृत्ति विग्रहयोः समानार्थकत्वभङ्गापत्तिः। अतः इति द्वितीयः दोषः। यत्कर्म प्राप्तिकर्ता आनन्दः इति विग्रहात् बोधः आनन्दकर्तृक प्राप्तिकर्म इत्याकारक समासात् बोधः अतएव वृत्ति विग्रहयोः समानार्थकत्वं न स्यात् भङ्गापत्तिः स्यात् इति दीक्षितमते दोषः। अतः दीक्षितस्तावत् यं स्वीकरोति तादृशः अर्थः दीक्षितैः न स्वीकर्तव्यः इति नागेशाभिप्रायः। किंच इदानीं भवन्तः अवलोकयन्तु किंच इति किंच शब्देन प्राप्तानन्दः इत्यस्मिन् विषये दोषान्तरम् उपस्थापयति नागेशभट्टः। नागेशभट्टः कथयति बहुव्रीहि समासस्य अनेकमन्न पदार्थे इति सूत्रेण यः बहुव्रीहि समासः भवति एतादृशस्य बहुव्रीहि समासस्य उपजीव्यं किमस्ति किं कारणं स्वीकृत्य अनेकमन्न पदार्थे इति सूत्रं प्रवर्तते। सर्वप्रथमं मया पूर्वम् उत्पादितं समसमान पदार्थातिरिक्तः यः अन्न पदार्थ तादृशम् अन्न पदार्थं क्रोडीकृत्य प्रथमान्तानां सुबन्तानां बहुव्रीहि समासो भवति। प्रथमान्तार्थातिरिक्तः पदार्थः अन्न पदार्थः अन्न पदार्थे वर्तमानं संपन्नं यद्यत् प्रथमान्तं सुबन्तं तेषां प्रथमान्तानां सुबन्तानां यः समासः सः बहुव्रीहि समासः इति सामान्यस्तावद् अनेकमन्न पदार्थे इति सूत्रस्य अर्थः। किन्तु इति विशेषार्थः यदा विचार्यते तदा अस्ति सामानाधिकरण्यं
उपजीव्य बहुव्रीहि समासो भवति। सामानाधिकरण्यानां समासे यद विशेष्यम एक धर्म सामानाधिकरणम अत्र समानार्थ समान विभक्त्यन्तेन उपस्थापितानां पदार्थानां अभेदान्वय सामानाधिकरणम इति तु न अत्र। एवं भूतं सामानाधिकरणम नागेशभट्टेन न विवक्षितम्। सामानाधिकरणं नाम एक धर्मी बोधकत्वम्। अहं कथयामि। सामानाधिकरणं नाम एक धर्मी बोधकत्व रूप सामानाधिकरणम्। एक धर्मी बोधकत्व समासेन यद्धर्मी बोधकत्वं विग्रहेणापि तद्धर्मी बोधकत्वम्। यदि समासेन आनंद कर्तृक प्राप्ति कर्म इति कर्म रूप धर्मी बोधकत्वेन समासः भवति, समासेन अर्थबोधः भवति। कर्म प्राप्तः आनंदः जम इति जम रूप धर्मी पदार्थ धर्मिणम उपजीव्य यदि समासः जायते। अन्न पदार्थः धर्मी वर्तते यम यम इति यत् कर्म तादृश कर्म पदार्थ रूप धर्मिणम गृहीत्वा धर्मिणम उपजीव्य धर्मी कर्म रूप धर्मी बोधकत्वम उपजीव्य यदि प्राप्तः आनंदः यम इत्यत्र समासः अनेक मन्न पदार्थे सूत्रेण कृतः तदा विग्रहादपि यम धर्मिणम उपजीव्य समासः विहितः तेन सूत्रेण विग्रहादपि तद्धर्मी बोधकत्वम अपेक्षितम्। विग्रहात् आनंद यत् कर्मक प्राप्तिकर्ता आनंदः आनंद धर्मी बोधकत्वम्। तर्हि विग्रहवाक्ये आनंदः विशेष्यः यत् कर्मक प्राप्तिकर्ता विशेषणीभूतं तत्वं वर्तते। अतः आनंद धर्मिक यत् कर्मक प्राप्तिकर्ता कर्तृत्व विशेषणक बोधः। तर्हि आनंद धर्मी बोधकत्वं वर्तते वाक्ये एवंच आनंद कर्तृक प्राप्ति कर्म इत्यत्र कर्म रूप पदार्थः यः धर्मी तद्धर्मी बोधकत्वं समासे। तर्हि एक धर्मी बोधकत्वं नास्ति दीक्षित मते। एक धर्मी बोधकत्व रूप सामानाधिकरणे समासो भवति। अत्र विभिन्न धर्मी बोधकत्वं धर्मी इत्यस्य अर्थः विशेष्यः। यत् कर्म प्राप्तिकर्ता आनंदः इत्यत्र आनंद धर्मिक बोधः। आनंद कर्तिक प्राप्ति कर्म इत्यत्र कर्म धर्मिक बोधः। भिन्न भिन्न धर्मिक बोधः दीक्षित मते भवति। एक धर्मी बोधकत्वं नास्ति। यदि एक धर्मी बोधकत्वं नास्ति तदा एक धर्मी बोधकत्व रूप सामानाधिकरणे बहुव्रीहि समासो भवति। बहुव्रीहि समासस्य इदम उपजीव्यं वर्तते। किमस्ति उपजीव्यं बहुव्रीहि समासस्य? एक समान धर्मी बोधकत्वं। समान धर्मी बोधकत्वं उररीकृत्य बहुव्रीहि समासो भवति। किंतु दीक्षितेन समासः कृतः किंतु समान धर्मी बोधकता तत्र नास्ति। समासे आनंद रूपस्य विशेषस्य तावद् बोधकत्वं वाक्ये आनंद रूपस्य विशेषस्य बोधकत्वम् आनंद धर्मी बोधकता वाक्ये वर्तते। कर्म रूप पदार्थ धर्मी बोधकता समासे वर्तते। अतः भिन्न भिन्न धर्मी बोधकता तत्र दीक्षित मते वर्तते। अतः समान धर्मी बोधकत्व रूपम यत् सामानाधिकरणं यत् बहुव्रीहि समासस्य उपजीव्यं तादृशम उपजीव्यं दीक्षित मते विनष्टं भवति। अतः सामानाधिकरणस्य हानि बहुव्रीहि समासस्य यदि उपजीव्यम् अतः एवं भूतः बोधः प्राप्तानन्दः इति विग्रहात् समासात् न स्वीकर्तव्यः इति नागेशाभिप्रायः। अहम् इदानीं पंक्तिं पठामि, भवन्तः शृण्वन्तु। किंच इदानीं दीक्षित मते समासाद् वाक्यात् यः बोधः तस्मिन् बोधे दोषम् उपन्यस्यति। तथा सति इत्यस्य अर्थः वाक्यात् अयं बोधः समासात् अयं बोधः। वाक्यात् यत् कर्मक प्राप्तिकर्ता आनंदः समासात् आनंद कर्तृक प्राप्तिकर्मी भूतः पुरुषः। यदि एवं भूते बोधे स्वीकृते बहुव्रीहि उपजीव्यस्य बहुव्रीहि समासोपजीव्यस्य बहुव्रीहि समासस्य उपजीव्यं किम
एक धर्मी बोधकत्व रूप समानाधिकरण्यम, एक धर्मी बोधकत्व नाम समान धर्मी बोधकत्व, समान विशेषकत्व, विग्रहे भिन्न विशेषकः बोधः, समासे भिन्न विशेषकः बोधः, अतः सामान्य विशेषक बोधकत्व रूप सामानाधिकरण्यम जद बहुव्रीहि समासस्य उपजीव्यम तद उपजीव्यम दीक्षित मते हानि उपजीव्यस्य हानि। अतएव लिखति नागेश भट्टः एक धर्मी बोधकत्व रूप सामानाधिकरणस्य हानि बहुव्रीहि समासोपजीव्यस्य हानि। अतः दीक्षितस्य यत् प्रत्युदाहरणम स संभवति न वा इति अन्या कथा, किंतु दीक्षितेन समासाद वाक्यात् यह बोधांगीकृतः सः बोधः न स्वीकर्तव्यः तस्मिन् बोधे बहूनि दूषणानि नागेश भट्टेन अत्र उपस्थापितानि सन्ति। एवञ्च त्रीणि दूषणानि मया उपस्थापितानि। सर्वप्रथमम् एकार्थी भावः कल्पः स्यात्, द्वितीयः दोषः वृत्तिविग्रहो समानार्थकत्वहानिः, तृतीयः दोषः बहुव्रीहि समासोपजीव्यस्य एकधर्मी बोधकत्वरूप सामानाधिकरणस्य हानिः इति दोषत्रयं नागेशभट्टेन अत्र उपस्थापितम्। इदानीं चतुर्थं दोषम् उपस्थापयितुं यतते नागेशभट्टः चतुर्थं दोषम् इदानीम् उपन्यस्यति। किञ्च एवम् अग्रिमः दोषः, अग्रिमं दूषणम् इदानीं नागेशभट्टेन दीयते। यदि एकधर्मी बोधकत्वरूप सामानाधिकरण्यं यत् बहुव्रीहि समासोपजीव्यं नाभ्युपेते तदा का क्षतिः। विचारयन्तु भवन्तः, विभावयन्तु भवन्तः सर्वेपि विद्वांसः। यदि एकधर्मी समानधर्मी बोधकत्वरूप सामानाधिकरण्यं बहुव्रीहि समासोपजीव्यस्य नाभ्युपेते तदा का क्षतिः। तदा नागेशभट्टः कथयति प्राप्त भार्यः इत्यत्र पुंबत्वा अनापत्तिः, पुंबद भावः न स्यात्। प्राप्त भार्यः इत्यत्र प्राप्ता भार्या एन, प्राप्ता भार्या यम एन इति मया तत्र अतिरिक्तम् उक्तं। प्राप्ता भार्या यम इति विग्रह तावद् वर्तते प्राप्ता भार्या यम, यतोहि प्राप्त इत्यत्र कर्तर्यक्ता प्रत्ययः, भार्या इति कर्ता, यम इति कर्म। यथा प्राप्तः आनन्दः यम तथैव प्राप्ता भार्या यम। तर्हि प्राप्ता भार्या यम इत्यत्र अत्र समासो जातः। समासेन तावत् प्राप्त भार्यः इति रूपं सिद्धं भवति। अत्र पुंबद भावः भवति। केन सूत्रेण? तत्र लंबायमानं सूत्रम इदानीं न स्मर्यते। बहुव्रीहि समासे एकं सूत्रं यत् सामानाधिकरणे तावत् पुंबद भावः तेन सूत्रेण विधीयते। भासित पुंस्कादनु सामानाधिकरणे अपूर्णी प्रियादिषु इत्याकारकं सूत्रं मन्येऽहं सर्वैः द्रष्टव्यम्। इदानीं सूत्रं मनसि नागच्छति, केवलं स्मरणम् आगच्छति यत् भासित पुंस्कादनु सामानाधिकरणे अपूर्णी प्रियादिषु इत्याकारकं यत् सूत्रं यस्य बहूनि उदाहरणानि तत्र दत्तानि वर्तन्ते, तत्र स्त्रिया पुंबद भासित पुंस्कादनु सामानाधिकरणे अपूर्णी प्रियादिषु इत्याकारकं सूत्रम् इदानीं स्मरणम् आगतम्। स्त्रिया पुंबद भासित पुंस्कादनु सामानाधिकरणे अपूर्णी प्रियादिषु, पूर्णी प्रियादिषु इति परित्यज्य इत्याकारकं परित्यज्य स्त्रियाः इत्यस्य स्त्रीत्वबोधकस्य शब्दस्य पुंबद भावः सामानाधिकरणे। यत्र सामानाधिकरणे भवति तत्र स्त्रीत्वबोधकस्य शब्दस्य पुंबद भावः। स्त्रियाः पुंबद भासित पुंस्काद अनुंग, तो स्त्रियाः पुंबद भासित इत्यस्य अर्थः पुंबद भासित शब्दात् ऊंग इति प्रत्ययं वर्जयित्वा तत्र भासित पुंस्कात् शब्दाद् यत्र टावादयः समागताः तादृशं स्त्रीत्व प्रतिपादकं यत् शब्दस्वरूपं तस्य शब्दस्वरूपस्य पुंबद भावः। अत्र प्राप्ता इत्यस्य पुंबद भावो भवति। प्राप्ता भार्या यम असौ प्राप्त भार्या। प्राप्त इत्यत्र भासित पुंस्का शब्दः वर्तते। कैश्चित् विद्वद्भिः टिप्पण्यां यन्त्रे तावत् पृष्टमासीत् भासित पुंस्का शब्दः किं
त्रिषु लिंगेषु वर्तते नवा तदा मया उक्तम समान प्रवृत्ति निमित्तं गृहीत्वा यस्य शब्दस्य प्रवृत्ति यस्य शब्दस्य प्रयोगः समानं प्रवृत्ति निमित्तं स्वीकृत्य भवति स एव शब्दः भाषित पुंस्कः तुल्य प्रवृत्ति निमित्तः शब्दः भाषित पुंस्कः भवति नपुंसकेऽपि स एव प्रवृत्ति निमित्तः पुंसेऽपि स एव तदेव प्रवृत्ति निमित्तम् एवंच नपुंसकेऽपि तदेव प्रवृत्ति निमित्तं स्त्रीष्वपि तदेव प्रवृत्ति निमित्तकं यदि तुल्यं प्रवृत्ति निमित्तं भवति तादृशं प्रवृत्ति निमित्तम् आदाय यदि शब्दस्य प्रवृत्तिः तदा सा शब्दः भाषित पुंस्कः अत्र प्राप्तः प्राप्तं प्राप्ता समानं तावत् प्रवृत्ति निमित्तं वर्तते प्राप्ति कर्तृत्वम् उभयत्रापि यदि स्त्री वर्तते तत्रापि प्राप्ति कर्तृत्वं यदि नपुंसकः कुलं वर्तते तत्रापि प्राप्ति कर्तृत्वं यदि कश्चित् पुरुषः तत्रापि प्राप्ति कर्तृत्वं तर्हि प्राप्ति कर्तृत्व रूपं यत् प्रवृत्ति निमित्तं तत् समानं तादृशं समानं प्राप्ति कर्तृत्व रूपं प्रवृत्ति निमित्तीकृत्य एतस्य प्राप्त शब्दस्य प्रवृत्तिः अतएव अयं शब्दः भाषित पुंस्कः भाषित पुंस्कात् स्त्रीत्वबोधकः प्रत्ययः ऊंग इत्याकारकं प्रत्ययं परित्यज्य आगतः टाप् प्रत्ययः तदन्तबोधकः शब्दः प्राप्तः शब्दः तस्य शब्दस्य पुंवद्भावः किन्तु कुत्र भवति पुंवद्भावः सामानाधिकरणे सामानाधिकरणे नामो एकधर्मी बोधकत्वं तर्हि एकधर्मी बोधकत्वरूप सामानाधिकरणम् उदरीकृत्य स्त्रिया पुंवद्भाषिक पुंस्कादनुं सामानाधिकरणे सूत्रस्य प्रवृत्तिः न दीक्षित मते प्राप्ता भार्यायम् इत्यत्र एक धर्मी बोधकत्व रूप सामानाधिकरणे नास्ति यतोहि दीक्षित मते यत् कर्मक प्राप्ति कर्त्री भार्या विग्रहात् बोधः एवंच समासात् तावद् समासात् बोधः भार्या कर्त्री प्राप्ति कर्म भार्या कर्तृक प्राप्ति कर्म इत्याकारक बोधा समासात् तर्हि विभिन्न धर्मी बोधकत्वेन अत्र सामानाधिकरणे नास्ति अतः सामानाधिकरणे अभावात् अत्र प्राप्ता इत्यस्य पुंवद्भावः न भविष्यति अतः पुंवद्भावानापत्तिः येन प्राप्त भार्या इति रूपं न सिद्ध्येत अतः दीक्षितेन यः बोधः अङ्गीकृतः सः बोधः न कैश्चित् विद्वद्भिः अङ्गीकर्तव्यः इति नागेशभट्टाभिप्रायः मन्येऽहं पुनः तावत् शेखरस्थं वाक्यं कथयामि शृण्वन्तु तत्र भवन्तो भवन्तः किंचैवं प्राप्ता भार्या यं सः प्राप्त भार्यः इत्यादौ पुंवत्वानापत्तिः कथं पुंवत्वानापत्तिः अग्रे स्वयमेव नागेशभट्टः लिखति पूर्वोत्तरपदयोः प्राप्ता भार्या इति पूर्वोत्तरपदयोः एक विशेष्यक प्रतीतिजनकत्वम् एक विशेष्यक प्रतीतिजनकता अपेक्षिता वर्तते दीक्षित मते एक विशेष्यक प्रतीतिजनकता नास्ति विग्रहात् यत् कर्मक प्राप्ति कर्त्री भार्या इति भार्या रूप विशेष्यस्य प्रतीतिः समासे तावत् कर्म पदार्थस्य विशेष्यस्य प्रतीतिः अतः एक विशेष्यक प्रतीति जनकत्व रूप वक्षमाणं यत् सामानाधिकरणं गृहीत्वा स्त्रियाः पुंवद्भाषित इदं सूत्रं प्रवर्तते तादृशं सामानाधिकरणम् अत्र नास्ति अतएव पुंवत्वानापत्तिः अतः दीक्षितोक्तं तावद् बोधतत्त्वं नाभ्युपेयं नाङ्गीकार्यम् इति नागेशभट्टः इदानीं दीक्षितं तावत् खण्डयति दीक्षितस्य यः बोधः सः बोधः नागेशभट्टेन खण्डितः अग्रे तावद् नागेशभट्टः अन्यत् तावत् तत्त्वम् उपस्थापयितुम् इच्छति सः कथयति यदि दीक्षितोक्तस्य बोधस्य तावद् खण्डनम् अस्माभिः क्रियते दीक्षितोक्तः बोधः नाभ्युपेयते नाङ्गीक्रियते तस्मात् भवतां मते कीदृशः बोधः तं बोधम् इदानीम् उपस्थापयतु इति नागेशभट्टः आत्मानं प्रस्तौति इदानीं स्वयमेव प्रस्तौति मन्मते कीदृशः बोधः तं बोधम् उपस्थापयितुम् इदानीं चेष्टते अहं पठामि तत्र भवन्तो भवन्तः सर्वेपि विद्वांसः शृण्वन्तु तस्मात् इत्यत्र अनेकानेक दूषणस्य सत्वात् दीक्षित मते चतुर्विध दूषण चतुष्टयस्य सत्वात् अतएव तस्मादित्यस्य अर्थः
एकः दोषः एकार्थी भावः कल्प्यः, द्वितीयः दोषः वृत्तिविग्रहो समानार्थभङ्गः, तृतीयः दोषः उपजीव्यस्य एकधर्मी बोधकत्वरूप सामानाधिकरण हानि, चतुर्थः दोषः पुंबत्वानापत्तिः इति दोषचतुष्टयस्य सत्वात्। तस्मादित्यस्य अर्थः दोषचतुष्टयस्य सत्वात् कालाः परिमाणिना इति सूत्रभाष्योक्तस्य वृत्तिविग्रहोः समानार्थकत्वस्य निर्वाहार्थं निर्वाहाय कालाः परिमाणिना इत्यस्मिन् सूत्रे भगवता भाष्यकारेण वृत्तिविग्रहोः समानार्थकत्वमिति अंगीकृतम् उदरीकृतम्। तस्मात् कीदृशः बोधः स्वीकर्तव्यः नागेशैः यत् कालाः परिमाणिना इति सूत्रोक्त वृत्तिविग्रह समानार्थकत्व रूप सिद्धान्तस्य हानिः नागेशमतेन स्यात्। अतएव नागेशभट्टः स्वीयं मतम् इदानीं बोध विषये उपस्थापयति। सः कथयति मन्मते प्राप्तः आनन्दः जम प्राप्ता भार्या यम अत्र वाक्ये समासे एकेव बोधः सः बोधः प्राप्तिकर्ता आनंद कर्म। प्राप्तिकर्ता आनंद कर्म प्राप्तः आनन्दः यम प्राप्तः इत्यस्य अर्थः प्राप्तिकर्ता, आनन्दः इति कर्ता वर्तते, तस्मात् प्राप्तिकर्तृ अभिन्नः आनन्दः। अग्रे यम इति यम इत्यस्य अर्थः कर्म, तस्मात् नागेशः कथयति प्राप्तिकर्ता आनंद कर्म इति विग्रहात् बोधः। प्राप्तानन्दः समासात् कः बोधः प्राप्तिकर्ता आनंद कर्म। तर्हि मन्मते प्राप्तिकर्ता आनंद कर्म विग्रहात् बोधः, समासादपि प्राप्तिकर्ता आनंद कर्म इति अयमेव बोधः। तर्हि वृत्तिविग्रहो समानार्थकत्व हानिः नास्ति, किन्तु भवन्तः विभावयन्तु। नागेशभट्टमते दोषः कीदृशः वर्तते? जं दोषम् अग्रे निवारयितुं प्रयतते नागेश, तं दोषम् इदानीम् उपस्थापयामि। नागेशमते बोधः प्राप्तानन्दः प्राप्तः आनन्दः जमिति वाक्यात् समासाद् वा एकेव बोधः प्राप्तिकर्ता आनंद कर्म। यादृशः विग्रहः बोधः तादृशः एव। प्राप्तः आनन्दः जब क्रमेण बोधः, प्राप्तः प्राप्तिकर्ता, आनन्दः यम आनंद कर्म, प्राप्तिकर्ता आनंद कर्म, अयं बोधः समासाद् विग्रहात्। अत्र दोषः कः? आनंद कर्म इति दोषः। प्राप्तिकर्ता आनंद कर्म, कर्म इति विशेष्य, कर्म विशेष्यं कारकञ्च, कर्म स्वरूपं कारकं यदि किंचित क्रिया निरूपितं भवति। अत्र उच्यते प्राप्तिकर्ता आनंद कर्म, आनंद निरूपितं कर्म कथं भविष्यति? आनंदस्तु प्रातिपदिकार्थः न तु क्रिया। प्राप्तिकर्ता आनंदः इत्यस्य अर्थः प्राप्तिकर्तृत्व विशिष्टः आनंदः। प्राप्तः आनंदः इत्यस्य अर्थः प्राप्तिकर्ता कर्तृभिन्नः आनंदः, एवञ्च प्राप्तिकर्तृत्व विशिष्टः आनंदः। तर्हि प्राप्तिकर्तृत्व विशिष्टः आनंदः इत्यत्र आनंद निरूपितं कर्म कथं भविष्यति? आनंदः प्रातिपदिकार्थः न तु क्रिया, क्रिया निरूपितं कारकं भवति। इदानीं कर्म कारकं आनंद निरूपितं न भविष्यति। तस्मात् आनंदे निरूपकत्वं कर्मणः, कर्म पदार्थस्य निरूपकत्वं आनंदे बाधितं वर्तते। यदि आनंद पदार्थे कर्मणः निरूपकत्वं तावत् बाधितं तर्हि कथम् एतादृशः बोधः नागेशमते भविष्यति इति नागेशस्य मते अयं प्रश्नः आगच्छति। तदा नागेशः कथयति मा चिन्तयन्तु, मन्येऽहं सत्यं यत् आनंद पदार्थ निरूपितं कर्म न भवति, किंतु निरूपकता यदि विशेष्ये बाधिता, यदि कस्यचित् पदार्थस्य निरूपकता विशेष्ये बाधिता, तदा विशेषणे तावत् निरूपकत्वम् विशेषणगतं निरूपकत्वं विशेष्ये आरोप्य तन्निरूपितत्वं ज्ञेयम् इति नागेशभट्टः कथयति। इदानीम् अहं पुनः उपस्थापयामि। प्राप्तिकर्ता आनंद कर्म इत्यत्र प्राप्तिकर्ता इति प्राप्ति ही विशेषणं वर्तते कर्तृत्व संसर्गेण आनंद पदार्थे। प्राप्ति विशिष्ट कर्ता वैशिष्ट्यं च कर्तृत्वेन अथवा प्राप्तिकर्तृ अभिन्नः आनंदः। नामार्थयोरभेदातिरिक्ता संबंधः अभ्युत्पन्नः। प्राप्तः इत्यस्य अर्थः आनंद पदार्थेन साकम् अभेदः, प्राप्तिकर्ता अभिन्नः। तर्हि प्राप्ति विशिष्ट आनंदे इत्यत्र विशेष्यः आनंदः, विशेषणं प्राप्तिः। आनंद
निरूपितत्वं बाधितं कर्मणि कर्म पदार्थ निरूपकता आनंद पदार्थे बाधिता तस्मात् विशेषणे बाधिता तस्य विशेष्ये बाधिता तस्य विशेष्यस्य विशेषणं प्राप्तिः तर्हि प्राप्तिक्रियायां कर्मणः निरूपकता न बाधिता तर्हि विशेषणे कर्मणः निरूपकत्वं वर्तते विशेष्ये आनंद पदार्थे कर्मणः निरूपकत्वं बाधितम् अतः विशेषणगतं निरूपकत्वं विशेष्ये आनंद पदार्थे आरोप्य तत्र कर्मणि तन्निरूपकत्वं बोध्यम् यथा उदाहरणं स्वर्गीध्वस्तः शिखीध्वस्तः स्वर्गीध्वस्तः स्वर्गीध्वस्तः इत्यत्र स्वर्गः अस्ति अस्ति स्वर्गी यथा शिखीध्वस्तः शिखा अस्ति अस्ति शिखी तर्हि स्वर्गीध्वस्तः यः स्वर्गी पुरुषः तस्य पुरुषस्य हानिः ध्वस्तः हानिः नाशः नास्ति अपितु तस्य पुरुषस्य यः स्वर्गः पुण्यः वर्तते सः स्वर्गः इदानीं ध्वस्तः तर्हि कस्यचित् पुरुषस्य यः स्वर्गः पुण्यविशेषः आसीत् सः ध्वस्तः न पुरुषः ध्वस्तः तथापि उच्यते स्वर्गी ध्वस्तः स्वर्गी न ध्वस्तः स्वर्गी पुरुषस्य स्वर्गः ध्वस्तः तर्हि कथं स्वर्गी ध्वस्तः ध्वंस प्रतियोगिता पुरुषे नास्ति न ध्वंसस्य प्रतियोगी सः पुरुषः अपितु ध्वंसस्य प्रतियोगी स्वर्गः स्वर्गः स्वर्गी पुरुषे विशेषणं यथा दंडी इत्यत्र पुरुषे दंडः विशेषणं तथैव स्वर्गः स्वर्गी यः पुरुषः तस्मिन् पुरुषे विशेषणं विशेषणे ध्वंस प्रतियोगिता स्वर्गे विशेषणे वर्तते सा ध्वंस प्रतियोगिता विशेषणगता या ध्वंस प्रतियोगिता तां सा प्रतियोगिता विशेष्ये पुरुषे आरोप्य यथा स्वर्गी ध्वस्तः इति प्रयोगः तथैव अत्रापि प्राप्तिकर्ता आनंद कर्म इत्यत्र कर्म पदार्थस्य निरूपकता विशेष्ये आनंदे न वर्तते किंतु तद विशेषणीभूता या क्रिया प्राप्ति तस्यां प्राप्तौ निरूपकत्वं तदेव निरूपकत्वं विशेष्ये आरोप्य प्राप्ता प्राप्तिकर्ता आनंद कर्म इति बोधः स्वीकर्तव्यः तस्मात् वृत्ति विग्रहो समानार्थकत्व एकधर्मी बोधकत्व कुत्र एवं भूतानि दोषणानि न सन्ति अतएव इदानीं ग्रंथं पठामि शृण्वन्तु भवन्तः विशेष्ये तन्निरूपकत्वबाधेन विशेष्ये प्राप्तिकर्ता आनंद कर्म इत्यत्र प्राप्तिकर्तृत्व विशिष्टः यः आनन्दः तस्मिन् आनन्दभूते विशेष्ये कर्म पदार्थस्य निरूपकत्वं बाधेन विशेषणभूत प्राप्तौ प्राप्तिकर्तृत्व विशिष्ट आनंदे तत्र विशेषणीभूताया प्राप्ति क्रिया तस्यां प्राप्तौ निरूपकत्वस्य परिवसानं विशेषणगत धर्मं विशेष्ये आरोप्य बोधः यथा स्वर्गी ध्वस्तः इतिवत् स्वर्गे ध्वंस प्रतियोगिता तत्स्वर्गवान् पुरुषे आरोप्य स्वर्गी ध्वस्त प्रयोगः तथैव अत्रापि शाब्दबोधस्तु विशिष्टे तदारोपेण उपपाद्यः विशिष्टे विशिष्टेति प्राप्तिकर्तृत्व विशिष्टे आनंदे निरूपकत्वम् आरोप्य बोधः उपपाद्यः अतः कुत्रचित् क्षतिः नास्ति अत्रैव अहम् एतावत् पर्यन्तम् उक्त्वा अत्रैव विरमामि भवन्तः सर्वेपि धन्यवादार्हाः सर्वेभ्यः कार्तज्ञम् अहं प्रयच्छामि अत्रैव विरमामि पुनः भगवन्तं विश्वनाथं भवानी जानीम् अन्नपूर्णां च पुनः पुण्येन प्रार्थये भवन्तः सर्वे स्वस्था भवन्तु शास्त्रे सर्वेषाम् उत्तरोत्तरं रतिः स्यात् इत्येव उक्त्वा विरमामि धन्यवादाः नमस्काराः।